श्री उमासहस्रं द्वितीयशतकं पञ्चमस्तबकः। श्रीखण्डचर्चामिव कल्पयन्त्यो मुहुः कपोलेषु सखीजनस्य श्रीकण्ठकान्ता हसितां कुरूणां श्रीमन्ति कुर्वन्तु जगन्ति भासः कीर्तिर्वलक्षा कुसुमायुधस्य स्वर्णाद्रिकोदण्डजयोन्नतस्य दरस्मितश्रीर्द्विरदास्य मातुः द्राघीयसीं वो वितनोतु भूतिं प्रमध्यमानामृतराशिवीची प्रोद्गच्छदच्छाच्छतुषारकल्पः युष्माकमिच्छां विदधत्वमोघां विघ्नेशमातुर्धरः सलेशाः चन्द्रातपः कश्चन सम्प्रसन्नो महेशनेत्रातिथितर्पणो नः मनोभिलाषं सफलीकरोतु महेश्वरी हासलवप्रकाशः लक्षवक्षो जपटां चलेन सार्धं कृतकेलयो नः पुरत्रयारातिकलत्रहासा भासो निरासं विपदां क्रियासुः भूयासुराया सहराणि तानि स्मितानि भूतेश मृगीदृशो नः येषां द्विषोऽभिभ्रतिदिग्वधूटी गण्डेषु कर्पूरपरागलीलां कुर्वन्तु कामं सफलं मदीयं कुलाद्रिकन्या हसितानि तानि येषां मयूखैः क्रियते सितार्द्रेः उद्यानवाटीषु नवो वसन्तः आम्रेडितं भूषणचन्द्रभासां नासा विभूषा महसां द्विरुक्तिः पुरारिनारी स्मितकान्तयो मे पूर्णानि कुर्वन्तु समीहितानि निर्माय विश्वालयमम्ब शर्वा स्त्वया समं शिल्पविदासशिल्पी विहर्तुमिच्छन्नैवोढुमैच्छा नारीं भवन्तीं पुरुषो भवंस्त्वां दिव्यं दुकूलं धवलं दधाना वेण्या फणीन्द्रोपमया लसन्ति प्रफुल्लराजीवविलोचना त्वं प्रपञ्चभर्तुर्नयनान्यहार्षीः प्रत्यङ्गबन्धं ज्वलदुत्तमं ते भुजङ्गराजोपमवेणीरूपम् आत्मैकनिष्ठस्य च विश्वभर्तुः आराधयामास विलोचनानि अभूस्त्वमाद्यस्य मनोमदाय स चापि ते प्रीतिपदं बभूव न केवलं वां सकलस्य चासीत् दाम्पत्यबन्धस्य तमम्बबीजं तवातिकान्ता नयनां तवृत्तिः वासः पुरारेश्च नवेन्दुहारी उभौ विवाहोत्सवपूर्वरङ्गं निर्वर्तयामास तुराधिरामे दातुं प्रभुः सान्त्वयितुं समर्थः कर्तुं क्षमस्तर्जयितुं च शक्तः संरक्षतान् तव सर्ववन्द्ये करस्तुषारां सुभृता गृहीतः प्रष्टुं न शक्या परमे परैस्त्वं स चान्यया चिन्तयितुं न शक्यः त्वमेव सर्वस्य स एव तेऽम्ब दाम्पत्यमेवं युवयोस्तु सत्यं निजाद्वतं सेन्दुत इन्दुमन्यम् उत्पाद्यते शम्भुरदाद्वतंसं मूर्तामिवासौ सुभगात्रिरात्रिं प्राप्य त्वदीयां कबरीं चकास्ते बभूविधागेन्द्रगृहे यदा त्वं सचेश्वरस्तत्र चकारवासं विलोकमानस्तव देवि विद्युत् पाञ्चालिकायाः कमनीयभावं सिद्धं स वां साधयितुं प्रवृत्तो योगं प्रदग्धो मदनश्च कल्पे
वशीतिकीर्तिं गिरिशस्य भर्तुं तुभ्यं त्वपर्णेति ययश्च कर्तुं घोरं तपश्चेद्रचित्तं त्वयापि प्राग्रूपभर्तुः समनुग्रहाय विहाय यत्नं क इह किलाम्भा सम्बद्धमभ्यर्थम् उपैतु जन्तुः ज्वलत्कपर्दो दहनाङ्कभालः कपालमाली करिकृद्दिवासाः भुजङ्गभूषो भसिताङ्गरागः पुष्पेषु वैरी परुषाट्टहासः श्मशानवासी पुरुषस्त्रिशूली जहारते चेदनघाङ्गिचेतः दृष्टान्तमर्थो यमवासनैव प्रीतिर्बहिः कारणमाश्रितेति रूपं पुरारेरथवा तदेतत् सेयञ्च चेष्टा समयान्तरेषु कान्तं वपुः कान्ततरश्च लीला स्त्वया समं खेलितुमेष धत्ते प्रवृष्टयक्षः समवेतसिद्धो नृत्यद्गणेन्द्रो विकसन्मुनीन्द्रः भूयोऽपि योगो युवयोर्हिमाद्रौ बभारमातर्महमद्वितीयं महेश्वरस्त्वां परिणीय लेभे यावात्मजौ द्वावनघाङ्गिमुख्यौ एकस्तयोर्भ्राम्यति विश्वमत्तुं भूभृत्तटीराश्रयते बतान्यः संकीर्तयन्त्यो जगतां जनन्यः कल्याणवार्तां कमनीयकीर्तेः इमः प्रमोदाय सतां भवन्तु सन्दर्भशुद्धा उपजातयोनः। इति श्री भगवान् महर्षि रमणास्ते वासिनो वासिष्ठस्य नरसिंहसूनोः गणपतेः कृत उमाशास्त्रे पञ्चमस्तबकः समाप्तः। ॐ उमायै नमः। ॐ उमायै नमः। ॐ उमायै नमः। ॐ उमायै नमः। ॐ श्रीमात्रे नमः।